द्वादशोऽध्यायः ध्यानम् ॐ विद्युद्दामसमप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् विद्युद्दामसमप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेतविलसद्धस्ताभिरासेविताम् कन्याभिः करवालखेतविलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदातिखेतविशिखांश्चापम् गुणम् तर्जनी हस्तैश्चक्रगदातिखेतविशिखांश्चापम् गुणम् तर्जनी बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे ॐ देव्युवास ॐ देव्युवास एभिस्तवैश्च माम् नित्यम् स्तोष्यते यत्समाहितः एभिस्तवैश्च माम् नित्यम् स्तोष्यते यत्समाहितः तस्याहम् सकलाम् बाधाम् नाशयिष्याम्यसंशयम् तस्याहम् सकलाम् बाधाम् नाशयिष्याम्यसंशयम् मधुकैटभनाशम् च महिषासुरघातनम् मधुकैटभनाशम् च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वधम् शुम्भनिशुम्भयोः कीर्तयिष्यन्ति ये तद्वद्वधम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषाम् दुष्कृतम् किञ्चिद्दुष्कृतोत्थानचापदः न तेषाम् दुष्कृतम् किञ्चिद्दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यम् न चैवेक्षवियोजनम् भविष्यति न दारिद्र्यम् न चैवेक्षवियोजनम् शरत्रुतो न भयम् तस्य दस्युतो वा न राजतः शरत्रुतो न भयम् तस्य दस्युतो वा न राजतः न शत्राननतौ यौघात् कदाचित् सम्भविष्यति न शत्राननतौ यौघात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च तदा भक्त्या परम् स्वस्ययनम् हि तत् श्रोतव्यम् च तदा भक्त्या परम् स्वस्ययनम् हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तत्तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम यत्रैतत्पच्यते सम्यङ् नित्यमायतने मम यत्रैतत्पच्यते सम्यङ् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजाया मग्निकार्ये महोत्सवे बलिप्रदाने पूजाया मग्निकार्ये महोत्सवे सर्वम् ममैतत्करितमुच्चार्यम् काव्यमेव च सर्वम् ममैतत्करितमुच्चार्यम् काव्यमेव च जानता जानता वापि बलिपूजाम् तथा कृताम् जानता जानता वापि बलिपूजाम् तथा कृताम् प्रतीक्षिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् प्रतीक्षिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्वितः तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्वितः
సర్వాబాధా వినిర్ముక్తో ధనధాన్యసుతాంజితః మనుష్యో మత్ప్రసాదేన భవిష్యతి న సంశయః శ్రుత్వా మమైతన్మాహాత్మ్యం తథాతోత్పత్తయశ్రుభాః పరాక్రమం చ యుద్ధేషు జాయతే నిర్భయ పుమాన్ ఋతవత్సంఖయం యాంతి కళ్యాణం సోపపద్యతే నందతే చ కులం పుంసాం మాహాత్మ్యం మమ శృణ్వతాం శాంతికర్మణి సర్వత్ర తథాద్దు స్వప్నదర్శనే గ్రహవీరాసు మాహాత్మ్యం శృణుయాన్ మమ ఉపసర్గాశ్రమం యాంతి గ్రహపీడాశ్చ దారుణాః దుర్స్వప్నం చ నృభిర్దృష్టం సుస్వప్నముపజాయతే బాలగ్రహాభిభూతానాం బాలానాం శాంతికారకం సంఘాతభేదే తనునాం మైత్రీకరణముత్తమం దుర్వృత్తానామశేషాణాం బలహానికరం పరం రక్షోభూతపిశాచానాం పఠనాదేవనాశనం సర్వం మమైతన్మాహాత్మ్యం మమ సన్నిధికారకం పశుపుష్పార్ఘ్యధూపైశ్చ గంధదీపైస్తథోత్తమైః విప్రాణాం భోజనైర్హోమైర్ప్రోక్షణీయైర్హర్నిశం అన్యైశ్చ వివిధైర్భోగైర్ప్రదానైర్వత్సరేణయా ప్రీతిర్మే క్రియతే తాస్మిన్ సకృత్సుదరితే శ్రుతే శ్రుతం హరతి పాపాని తథారోగ్యం ప్రయచ్చతి రక్షాం కరోతి భూతేభ్యో జన్మనాం కీర్తనం మమ యుద్ధేషు చరితం యన్మే దుష్టదైత్యనిబర్హణం తస్మిన్ శ్రుతే వైరికృతం భయం పుంసాం న జాయతే యుష్మాభిస్తుతయో యాశ్చ యాశ్చ బ్రహ్మర్షిభిః కృతాః బ్రహ్మణాచకృతాస్తాస్తు ప్రయచ్ఛంతి శుభాం మతిం అరణ్యేత్రాంతరే వాపి దావాగ్ని పరివారితః దస్యుభిర్వావృతశూన్యే గృహీతో వాపి శత్రుభిః సింహవ్యాఘ్రానుయాతో వా వనే వా వనహత్సిభిః సింహవ్యాఘ్రానుయాతో వా వనే వా వనహత్సిభిః
राज्ञा क्रुद्धेन साज्ञप्तो मध्यो बन्धगतोऽपि वा राज्ञा क्रुद्धेन साज्ञप्तो मध्यो बन्धगतोऽपि वा आघूर्णितो वा वहतेन क्षितः कोते महार्णवे आघूर्णितो वा वहतेन क्षितः कोते महार्णवे पदरस्तु चादिशत्रेषु सङ्ग्रामे भृजदारुणे पदरस्तु चादिशत्रेषु सङ्ग्रामे भृजदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन्ममैतच्चरितम् नरो मुच्येत सङ्कटात् स्मरन्ममैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणः तथा मम प्रभावात् सिंहाद्यादस्य वो वैरिणः तथा दूरादेव पलायन्ते स्मरतश्चरितम् मम दूरादेव पलायन्ते स्मरतश्चरितम् मम विधिनुवाच विधिनुवाच इत्युक्त्वाता भगवती चण्डिका चण्डविक्रमा इत्युक्त्वाता भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानाम् तत्रैवान्तरधीयत पश्यतामेव देवानाम् तत्रैवान्तरधीयत तेऽपि देवा निरातङ्कास्त्वाधिकाराण्यथा पुरा तेऽपि देवा निरातङ्कास्त्वाधिकाराण्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहरारयः यज्ञभागभुजः सर्वे चक्रुर्विनिहरारयः दैत्याश्च देव्या निहते कुम्भे देवरिपौयुधि दैत्याश्च देव्या निहते कुम्भे देवरिपौयुधि जगद्विध्वंसिनि तस्मिन्महोऽग्रे तुलविक्रमे जगद्विध्वंसिनि तस्मिन्महोऽग्रे तुलविक्रमे निशुम्भे च महावीर्ये तेषाः पातालमायुजुः निशुम्भे च महावीर्ये तेषाः पातालमायुजुः एवम् भगवती देवी सानित्यापि पुनः पुनः एवम् भगवती देवी सानित्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनम् सम्भूय कुरुते भूपजगतः परिपालनम् तयैतन्मोक्ष्यते विश्वम् तैव विश्वम् प्रसूयते तयैतन्मोक्ष्यते विश्वम् तैव विश्वम् प्रसूयते सायाचिता च विज्ञानम् पुस्तारद्भिम् प्रयच्छति सायाचिता च विज्ञानम् पुस्तारद्भिम् प्रयच्छति व्याप्तम् तयैतत्सकलम् ब्रह्माण्डम् मनुजेश्वर व्याप्तम् तयैतत्सकलम् ब्रह्माण्डम् मनुजेश्वर महाकाल्या महाकाले महामारीस्वरूपया महाकाल्या महाकाले महामारीस्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिम् करोति भूतानाम् सैव काले सनातनी स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदा गृहे भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्पूजिता पुष्पैर्भूपगन्धादिभिः तथा सुता सम्पूजिता पुष्पैर्भूपगन्धादिभिः तथा ददादिवित्तम् पुत्रांश्च मतिम् धर्मे गतिम् शुभाम् ददादिवित्तम् पुत्रांश्च मतिम् धर्मे गतिम् शुभाम् ॐ ॐ इति श्रीमार्कण्डेयपुराणे इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे सावर्णिके मन्वन्तरे देवी माहात्म्ये फलस्तुतिर्नाम द्वादशोऽध्यायः।
దేవీ మాహాత్మ్యే ఫలస్తుతిర్నామ ద్వాదశోధ్యాయః.